ते विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रयं लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः येषामिन्देवरस्यामो हृदयस्यो जनार्दनः आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। ॐ श्री पार्वती परमेश्वराभ्यां नमः। ॐ श्री लक्ष्मीनारायणाभ्यां नमः। ॐ श्री शची पुरंदराभ्यां नमः। ओं श्री मुहूर्तस्तु मुहूर्तो अस्तु सभायै नमः। मेधासुवर्चितः चन्दपुष्पदानुधत्रुणवर्चितप्रार्चितप्रियः अशोकपत्रं शुभकङ्कणस्य वापिनापतिरक्षतु रक्षतु कङ्कणं पार्वती परमेश्वराय रिक्षाय शुभकङ्कणं वनमाली गदीशाङ्गी शङ्की चक्रेशनन्दकी श्रीमान् नारायणो विष्णुः वासुदेवो अभिरक्षतु अशोकपत्रं शुभकङ्कणस्य वापिनापतिरक्षतु रक्षतु कङ्कणं लक्ष्मीनुसुरं करोमि दाम्पर्चो अभिवृद्धिकङ्कणं प्रियं वर्धिष्यमायुष्यमारोग्यमाविदां शोभमानमख्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुः वा अच्युतप्रार्चितप्रियमेधा सुवर्चितः चन्दपुष्पदामुधत्रुण अच्युतप्रार्चितप्रियः अशोकपत्रं शुभकङ्कणस्य वापिनापति रक्षतु रक्षतु कङ्कणं लक्ष्मीनृसिंहस्य पार्वती परमेश्वराय नित्याय शुभकङ्कणम् प्राणानाचम्या ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ शङ्का ॐ पुरुषोत्तमाय नमः ॐ धोक्षजाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः। अद्य ब्राह्मण द्वितीय प्राराब्धे श्री श्वेतोवराहकल्पे वैवस्वतमन्वन्तरे कलयुगे प्रमोपादे जम्भोद्वीपे चन्द्रक्षेत्रपट्कोण्डे जम्भोद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरप्रदेशे कृष्णागोदावर्योर्मध्यप्रदेशे अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेनः प्रभावादिसंवत्सराणां मध्ये श्री विश्वावसुनाम संवत्सरे भाद्रपदमासे शुक्लपक्षे अध्यवासरे शवितिं भौमवासरे शुभयोगे शुभवासरे शुभनक्षत्रे शुभकरणे एवं गुणविशेषणविशिष्टायाम् अस्यां शुभतिथौ यजमानस्य गोत्रोद्भवस्य जातिवंशोद्भवस्य मधुसूदननामधेयस्य धर्मपत्नीः भारतीनामधेयस्य पुत्रस्य कृष्णानामधेयस्य सौजन्या धर्मपत्नीं पुत्रस्य आराध्यानामधेयस्य अक्षया नामधेयस्य अभिराम नामधेयस्यां सह कुटुम्बस्य च परिवारस्य लोककल्याणार्थं श्री सिद्धिबुद्धिवरसिद्धिविघ्नेश्वर स्वामी कृपाकटाक्षसिद्ध्यर्थं చెప్పండి मम सह कुटुम्बस्य क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विधा फल पुरुषार्थ सिद्ध्यर्थं श्री सिद्धिबुद्धि वरसिद्धि विघ्नेश्वर स्वामी अनुग्रह कटाक्ष सिद्ध्यर्थं श्री विनायक नवरात्रि उत्सव प्रथम दिवसे सायंकाल षोडश उपचार पूजां अहं कारयिष्ये। अक्षंतलो आ कलशं नीళ్ళలో వేసేయండి। ओम गंगे जयमुने जयवां कृष्णा गोदावरी सरस्वती नर्मदा सिंधु निरुद्धर చేయబెట్టండి। శాంతిరస్తు नर्मदा सिंधु कावेरी जलेस्मिन् सन्निधिं कुर्वं शांतिरस्तु पुष्टिरस्तु तुष्टिरस्तु आयुष्यमस्तु अविघ्नमस्तु धनकनकवस्तु वाहनायुरारोग्य ऐश्वर्य अखंड लक्ष्मी कटाक्ष सिद्धिरस्तु श्री विघ्नेश्वर स्वामी कृपा कटाक्ष सिद्धिरस्तु तथास्तु। नमस्कारं చేసుకోండి। కలశోదకేన పసుపు కుంకుమ వేయండి। కలశంలో హరిద్రాచూర్ణం సమర్పయామి। పుంరాం దురాదర్శాం నిత్యపుష్టాంగరేషణేమేశ్వరేగం सर्वभूतानां कुंकुमय्य शर्करादिवेदनं समर्पयामि। ओं भूर्भुवस्सुवः तत्सवितुर्वरेण्यं प्रतिमुख्यतां धूपमाग्रापयामि। प्रत्यक्षदीपं सन्दर्शयामि। धूपदीपानान्तरं शुद्धाचमनीयं समर्पयामि। कलशोदकेन नानाविधपरिमलपट्टवासद्रव्याणि समर्पयामि। आवाहनीयार्थे मल्ली 2 अक्षंतर्वेदितं పెట్టండి। गंगे जयमुने जयवां कृष्णा गोदावरी
सरस्वती नर्मदा सिंधु कावेरी जलेस्मिन् सन्निधिं कुर्वन् कलशोदकेन जले आत्मानां सम्प्रोक्षयः पुष्पं घोषणीयदनुकोण्डि अपवित्र पवित्रो वा सर्वावस्थाङ्गभूतो ईश्वरे पुण्डरीकाक्षं सभाभ्या अन्तरश्रुतिः तेन पूजा सामग्री तेन देवा पवित्रेण आत्मानां पुनरे सदा तेन सहस्रधारेण खण्डदीपाराधनं प्रज्वालयामि देवे परायणे दूर्वारोहन्तमुच्यते उदाच्च पुण्डरीकानि समुद्रं परिकल्पयामि खण्डदीपाराधनं प्रज्वालयामि ॐ ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं दीपाराधनं दुर्जनहं सम्प्रदते दीपमाग्रापयामि ज्योतिब्रह्मस्वरूपिणीमास्तुते ध्यायामि गन्धपुष्पाक्षितैः श्रद्धस्वः नानाविधपरिमलपत्रः पुष्पैः पूजयामि पुष्पने दूर्वारोहन्तु पुष्पिनी उदाश्च पुण्डरीकाणि समुद्रस्य ग्रहायने दीपमाग्रापयामि प्रत्यक्षदीपम् ओम श्रीमन्महागौरी देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि अक्षंतरं वेసి దండం పెట్టండి ఆవాహయామి ఆసనం సమర్పయామి ఉపచారిక స్నానం సమర్పయామి పుష్పం తోటి నీళ్లు చల్లండి ఓం ఆపో ఇష్టామయో భవస్థానమూర్ధే దదాతునః మహేరణాయ చక్షసేయో వసుదమూర్గః తస్య భాజేనైకః ఉషతీరవమాతరః తస్మాతరంగమావహే యక్షక్షే జన్మదాపో జనేతాంజనః వస్త్రయుగ్మం పరికల్పయామి రక్తవస్త్రద్వయం చారుదీక్ష్యం చ మంగళం गौरीं देवता प्रीत्यर्थं गंधं परिकल्पयामि गंधं वेयंడి पस्पु कुंकुम वेयंడి गंधद्वारां दुरादर्शां पुष्पपुष्टाङ्गरीषिणीश्वरीं सर्वभूरिभ्ये नमः ओं महाकन्याय नमः ओं सरस्वत्यै नमः नानाविधपरिमलपत्रपुष्पैः पूजयामि पुष्पाणि समर्पयामि कदलीफलोपकारनिवेदनं समर्पयामि शर्करोपकार शर्करोपकार कदलीफलनिवेदनं समर्पयामि पुष्पं तोटि नीళ్లు చల్లండి मध्ये मध्ये पानीयं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ओं मनोहरमाग्नेयमः गौरी देवताभ्यो नमः धूपमाग्रापयामि धूपं सन्दर्शयामि अक्षन्तरे संस्कार చేసుకోండి सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते कात्यायनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गं प्रचोदयात् महागौरी देवताभ्यो नमः सुप्रियतो सुप्रसन्नो वरदा भवतु वः श्री ब्रह्म विष्णु परमेश्वर रूपस्य कलशमावाहयामि రెండక్షంతో తీసుకొని కలశం మీద వేసి దండం పెట్టండి బ్రహ్మ విష్ణు పరమేశ్వర కలశమావాహయామి ఆసనం సమర్పయామి ఉపచారిక స్నానం సమర్పయామి ఓం తదేవ దేవతాభ్యో నమో నమః నమో నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాత్ ఓం చతుర్ముఖాయ విద్మహే వేదాత్మనాయ ధీమహి తన్నో బ్రహ్మ ప్రచోదయాత్ బ్రహ్మ విష్ణు పరమేశ్వర రూపस्य కలశమావాహయామి రత్నసింహాసనం పరికల్పయామి ఉపచారిక స్నానం సమర్పయామి పుష్పం తోటి నీళ్లు చల్లండి ఓం గంగే యమునే చైవాం కృష్ణా గోదావరి సరస్వతి నర్మదా సింధు కావేరి జలేస్మిన్ సన్నిధిం కుర్వం స్నానాంతరం శుద్ధాగమనీయం సమర్పయామి तद्वारां दुरादर्शां इष्टपुष्टाङ्गरीषणीमेश्वरीं सर्वभूतानां त्वां योगक्वेद्यं गन्धान्धारयामि परिमलपत्रपुष्पैः पूजयामि पुष्पाणि समर्पयामि शर्करोपकार कदलीफलनिवेदनं समर्पयामि सत्यं प्रभुजेनामृतमस्तु मध्ये मध्ये पानीयं समर्पयामि कदलीफलोपकार शर्करोपकार निवेदनं समर्पयामि मध्ये मध्ये पानीयं समर्पयामि ओं भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अमृतमस्तु अमृतोपमस्त्रभिः श्री कलशस्य देवताप्रीत्यर्थं धूपमाग्रापयामि दशाङ्गं कुकुलोदेवं सुगन्धिं सुमनोहरमाग्नेय सर्वदेवानां धूपोऽयं प्रतिमुक्तिदां धूपमाग्रापयामि
यच्चक्षुदीपं सन्दर्शयामि धूपदीपानान्तरं शुद्ध आचमनीयं समर्पयामि ओम अक्षन्तर्वष्टं समाख्येकनात्माकुष्ठौ सुधाकरा सर्वे सप्तद्वीपावसुन्दरा ऋग्वेदोदय यजुर्वेदो सामवेदो अथर्वणः अङ्गैश्चसहितपूर्वां सर्वे कलशां भुजमास्यः आयन्तु कलशानिधाय ब्रह्मविष्णुपरमेश्वराय नमो नमः आवाहयिष्यते कलशस्थापयामि पूजयामि यथर्थे आवाहयामि आवाहयामि आचनं समर्पयामि उपचारिकस्नानं समर्पयामि ओम उपचारिकस्नानं समर्पयामि ओम आपोषयामि ओम वैरैवः सुषदेवमातरः तस्मादरङ्गमावके चक्षे जिन्वदः आपोजनेकाञ्जनः स्नानं समर्पयामि स्नानानन्तरं शुद्धाचमन्त्यं समर्पयामि स्नानदिशा वर्तमानो निवेशयन्नमृतं लक्ष्मीकिरञ्जनेन सवितारदेनादिभूयादुपनानि पश्यन्तु साङ्गां सायितां सशक्तिमित्रपुत्रपरिवारसमेतं श्री सूर्यग्रहस्थापयामि पूजयामि कर्वेशि अक्षन्तवेश्य अन्नवेदनः सूर्यग्रहस्थापयामि पूजयामि आत्मनमस्कारां समर्पयामि ओम ओम आप्यायस्मरमेत्ते विश्वदत्वमवृष्ट्यं भवावादिष्टसङ्गते साङ्गां सायितां सशक्तिमित्रपुत्रपरिवारसमेतं श्री चन्द्रग्रहम् आमूलम् आ चन्द्रग्रहस्थापयामि चन्द्रग्रहस्थापयामि पूजयामि आत्मनमस्कारान् समर्पयामि ओम धरणीगर्भसम्भूतं विद्युत्काञ्चनसन्निभं कुमारं सिद्धिहस्तं च मङ्गलं प्रणमाम्यहं साङ्गां सायितां सशक्तिमित्रपुत्रपरिवारसमेतं श्री कुजग्रहस्थापयामि पूजयामि हौमाय ग्रहस्थापयामि पूजयामि आत्मनमस्कारान् समर्पयामि सशक्तिमित्रपुत्रपरिवारसमेतं श्री बृहस्पति ग्रहस्थापयामि पूजयामि आत्मनमस्कारान् समर्पयामि पूजयामि आत्मनमस्कारान् समर्पयामि ओम शमद्भिरग्निविद्वरश्चन्नस्तपतिः शनेश्वरग्रहस्थापयामि पूजयामि आत्मनमस्कारान् समर्पयामि ओम अर्धकायं महावीरं चन्द्रादित्यविवर्धनं सिंहका गर्भसम्भूतं तं राहुं प्रणमाम्यहं साङ्गां सायितां स्वशक्तिमित्रपुत्रपरिवारसमेतं श्रीराहुग्रहस्थापयामि पूजयामि आत्मनमस्कारान् समर्पयामि राहुग्रहस्थापयामि पूजयामि आत्मनमस्कारान् समर्पयामि ओम पाराशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं साङ्गा शर्करोपकारनिवेदनं समर्पयामि शर्करोपकारनिवेदनं सवितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् आपोऽस्मद्रसोऽमृतमस्तुः अमृतोपमश्वरदिः शर्करानिवेदनं समर्पयामि आदित्यादिनवग्रहदेवताभ्यो नमो नमः नानाविधपरिमलघट्टवासनप्याणीं समर्पयामि दशाङ्गं कुकुलोपेतं सुगन्धिं सुमनोहरमाग्नेय नवग्रहदेवानां भूपोजं प्रतिगुप्तं शुक्लिपण्डित आग्नेय नवग्रहदेवानां भूपोजं प्रतिगुप्तिकां भूपमाग्रापयामि प्रत्यक्षदेवं सन्दर्शयामि धूपदीपानान्तरं शुद्धाचमनीयं समर्पयामि आदित्यादिनवग्रहदोषानिवारणार्थं योगकल्याणार्थं श्रीसिद्धिविश्वरसिद्धिविघ्नेश्वरस्वामी अनुग्रहकटाक्षसिद्ध्यर्थं विघ्नेश्वरमण्डपे अहविच्छादिनवग्रह मण्डपस्थापनं पूजनहं करिष्ये अक्षन्तर्वेश्वरं सोमाय मङ्गलाय बुधाय गुरुशुक्लशनित्यश्च राहवे कीतवे नमो नमः आवाहयामि स्थापयामि पूजयामि आत्मनमस्कारान् समर्पयामि अतः श्रीविघ्नेश्वरस्वामी प्रीत्यर्थं पजान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा श्रीसिद्धिबुद्धिवरसिद्धिविघ्नेश्वरस्वामिनः आवाहयामि आसनं समर्पयामि ओम आपो इष्टामयो भुवस्थानवो चेतनातुनः मघेरणाय गच्छते यो वस्तुतमोरतः तस्य भाजेन इदः कुशवीरवमातरः तस्मादरङ्गमावहे यक्षक्षे जन्मतावोजनेताञ्जनः गङ्गे जयमुने जीवान् कृष्णा गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु स्नानान्तरं शुद्ध आदिशनेमीश्वरेकं सर्वभूतानां त्वां योपक्वयेत्यं कुङ्कुमाविलेपनं समर्पयामि ओम कैलासवासरीं देवी कस्तूरितिलकाधरीं कार्णीं विन्ध्या गौरी कुङ्कुमान् मातृकारिणीं गन्धं परिकल्पयामि तत्संयोरावृणीं देवरेकं चतुष्पदे ओम शान्ति शान्ति शान्तिः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादशभोमिं विश्वतो वृत्तान्
अक्षदिक्तत्पशाङ्गुणं पुरुष एवं यज्ञोपवीतं परमं पवित्रं प्रजापते सहजं पुरस्तादायुष्यमक्रियं प्रतिपुत्रं यज्ञोपवीतं यज्ञोपवीतं परमं पवित्रं प्रजापते सहजं पुरस्तादायुष्यमक्रियं यज्ञोपवीतं परमस्तु तेजः यज्ञोपवीतवस्त्रान् धारयामि आवाहनीयाम् अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि परिमलभट्टवासद्रव्याणि समर्पयामि श्री सिद्धिबुद्धिवरसिद्धिविघ्नेश्वरस्वामिनः ओं गणेशाय नमः ओं श्री विघ्नेश्वरपत्रं मातीपत्रं पूजयामि ओं गणाधिपाय नमः बृहतीपत्रं पूजयामि ओं श्री उमापुत्राय नमः बिल्वपत्रं पूजयामि ओं गजाननाय नमः दूर्वायुग्मपत्रं पूजयामि ओं हरसूनवे नमः श्री हरसूनवे नमः दुष्टूरपत्रं पूजयामि ओं लम्बोदराय नमः मधुरीपत्रं पूजयामि ओं गुहाग्रजाय नमः अपामार्गपत्रं पूजयामि ओं गजकर्णाय नमः तुलसीपत्रं पूजयामि ओं एकदन्ताय नमः शूतपत्रं पूजयामि ओं विकटाय नमः कणवीरपत्रं पूजयामि ओं भिन्नदन्ताय नमः विष्णुक्रान्तपत्रं पूजयामि ओं गतवे नमः दामेश्वरस्वामी प्रोत्यर्थम् अदैकविंशति पत्राणि समर्पयामि योगाय नमः ओं एकदन्ताय नमः ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजगन्निकाय नमः ओं लम्बोदराय नमः ओं लम्बोदराय नमः ओं विकटाय नमः ओं विघ्नराजाय नमः ओं बालचन्द्राय नमः ओं पूर्वजाय नमः ओं गजाननाय नमः ओं विघ्नराजाय नमः ओं विनाशकाय नमः ओं प्रणिमासुराय नमः ओं त्रिमुखाय नमः ओं प्रमुखाय नमः ओं सुमुखाय नमः ओं कृतिने नमः ओं सुप्रदीप्ताय नमः ओं सुकलितये नमः ओं सुराध्यक्षाय नमः ओं सुरारिक्ताय नमः ओं महागणपतये नमः ओं मान्याय नमः ओं महाकालाय नमः ओं महाबलाय नमः ओं हेरम्बाय नमः ओं लम्भघटराय नमः ओं रस्वग्रीवाय नमः ओं प्रथमाय नमः ओं प्राज्ञाय नमः ओं प्रमोदाय नमः ओं मोदकप्रियाय नमः ओं विघ्नहन्त्रे नमः ओं विघ्नकर्त्रे नमः ओं विघ्नहन्त्रे नमः ओं विश्वनेत्रे नमः ओं विराट्पतये नमः ओं श्रीपतये नमः ओं वाक्पतये नमः ओं शृङ्गारिणे नमः ओं अश्रितवत्सराय नमः ओं शिवप्रियाय नमः ओं शीघ्रकारिणे नमः ओं शाश्वताय नमः ओं बल्वानिकाय नमः ओं बलोत्थिताय नमः ओं भक्तनिधये नमः ओं भावगम्याय नमः ओं भावात्मजाय नमः ओं अग्रगामिने नमः ओं मन्त्रकृते नमः ओं कामिकरप्रभाय नमः ओं श्रीसर्वाय नमः ओं सर्वोपास्याय नमः ओं सर्वकर्ते नमः ओं सर्वनेत्रे नमः ओं सर्वसिद्धिप्रदाय नमः ओं पञ्चहस्ताय नमः ओं पार्वतीनन्दनाय नमः ओं प्रभवे नमः ओं कुमारगुरवे नमः ओं कुञ्जासुरबन्धनाय नमः ओं कान्तिमतये नमः ओं श्रुतिमतये नमः ओं कामिने नमः ओं कवित्तवरप्रियाय नमः ओं ब्रह्मचारिणे नमः ओं ब्रह्मरूपिणे नमः ओं ब्रह्मविद्यावितराय नमः ओं महोत्सदाय नमः ओं मदोत्कराय नमः ओं महावीराय नमः ओं मन्त्रिणे नमः ओं मङ्गलदुष्वराय नमः ओं प्रमदाय नमः ओं चायसे नमः ओं यक्षकिन्नरसेविताय नमः ओं गङ्गासुताय नमः ओं गणाधीशाय नमः ओं गम्भीरनिनदाय नमः ओं वटवे नमः ओं ज्योतिषे नमः ओं अक्रान्तचितचित्रभवे नमः ओं अभीष्टवरदाय नमः ओं मङ्गलप्रदाय नमः ओं अव्यक्तरूपाय नमः ओं अक्षोभ्याय नमः ओं पुराणपुरुषाय नमः ओं पूष्णे नमः ओं पुष्करोक्षिप्तवारणाय नमः ओं अग्रगण्याय नमः ओं अग्रपूज्याय नमः ओं अपाकृतपराक्रमाय नमः ओं सत्यधर्मिणे नमः ओं सख्ये नमः ओं सरसाम्बुदये नमः ओं नगेशाय नमः ओं विशदाङ्गाय नमः ओं मणिकिङ्कणीमेकराय नमः ओं समस्तदेवतामूर्तये नमः ओं सहिष्णवे नमः ओं ब्रह्मविद्यादिदानभवे नमः ओं विष्णवे नमः ओं विष्णुप्रियाय नमः ओं भक्तदेविताय नमः ओं चिदमन्मदाय नमः ओं ऐश्वर्यकारणाय नमः ओं सततोस्थिताय नमः ओं विश्वकृषे नमः ओं विश्वरक्षाविधानकृतये नमः ओं कल्याणगुरवे नमः
ओम परजैने नमः ओम समस्त जगदाधाराय नमः ओम श्री विघ्नेश्वराय नमः ओम श्री महागणाधिपतये नमो नमः नमस्कार చేసుకోండి बोलो विघ्नेश्वर महाराज की जय बोलो गजानन महाराज की जय श्रीमन्महागणाधिपति सुप्रियतो सुप्रसन्न नानाविध परिमल मंत्र पुष्पै पूजयामि पुष्पाणि समर्पयामि धूपमाग्रापयामि दशाङ्गं पुरोवेदं सुगन्धिं सुमनोहरमात्मेय सर्वदेवानां उमासुतनमस्तुभ्यं गृहाणवरदोपवासे सिद्धिबुद्धिवरसिद्धिविघ्नेश्वरस्वामि प्रीत्यर्थं स्नोहरो आग्नेय सर्वदेवानां धूपोजं प्रतिमुख्यतां धूपमाग्रापयामि प्रत्यक्षदेवं विन्धार्पणमस्तु श्री विघ्नेश्वरस्वामि प्रीत्यर्थं नारिकेलनिवेदनं शिर्करोपकारनारिकेलनिवेदनं समर्पयामि ओं भूर्भुवस्सवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् आपो ज्योतिर्गोमृतं पुण्डरीकाक्षाय नमः पुण्डरीकाक्षाय नमः ओं प्राणाय स्वाहा ओं ज्ञानाय स्वाहा ओं उदानाय स्वाहा ओं अपानाय स्वाहा ओं समानाय स्वाहा ओं सप्राणाय स्वाहा ओं ब्रह्मण्ये स्वाहा ओं भूर्भुवस्सवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओं प्रथमं प्रास्य द्वितीयं प्रास्य तृतीयं प्रास्य चतुर्थं प्रास्य पञ्चमं प्रास्य षष्ठस्कार शर्करोपकार गुरोपकार फलोपकार नारिकेलोपकार महानिवेदनं समर्पयामि श्री सिद्धिबुद्धिवरसिद्धिविघ्नेश्वरस्वामि प्रीत्यर्थम् अमृतमस्तु अमृतोपमस्करतिः सर्वात् जय गणेश देवा माता की पार्वती पिता महादेवा की पार्वती पिता महादेवा एक दंत दयावंत चार भुजाधारी एक दंत दयावंत चार भुजाधारी माते सिंदूर सोके मूर्त की सवारी माते सिंदूर सोके मूर्त की सवारी पान चढ़े फूल चढ़े और चढ़े मेवा पान चढ़े फूल चढ़े और चढ़े मेवा लडवन का भोग लगे संत करे देवा लडवन का भोग लगे संत करे देवा जय गणेश जय गणेश जय गणेश देवा माता की पार्वती पिता महादेवा अंधन को आंख देता कोढ़ियन को काया अंधन को आंख देता कोढ़ियन को काया वांझन को पुत्र देता निर्धन को माया सूर श्याम शरण आवे सफल कीजे सेवा सूर श्याम शरण आवे सफल कीजे सेवा माता की पार्वती पिता महादेवा माता की पार्वती पिता महादेवा जय गणेश जय गणेश जय गणेश देवा माता की पार्वती पिता महादेवा दीनन की लाज को शंभुत को बारी दीनन की लाज को शंभुत को बारी मनोरथ को पूरा करो जय हो बलिहारी मनोरथ को पूरा करो जय हो बलिहारी फूल चढ़े कान चढ़े और चढ़े मेवा फूल चढ़े कान चढ़े और चढ़े मेवा लडवन का भोग लगे कर करे देवा जय गणेश जय गणेश जय गणेश देवा माता की पार्वती पिता महादेवा बोलो विघ्नेश्वर महाराज की मंगलम कमलाः भुजगस्तूरे दर्शनाञ्जलवक्षसे यादवहत्रिनिवासाय सम्पदपुत्राय मङ्गलं गणानां त्वां गणपतिं हवामहे कविं कवीनाम् उपनस्रवस्त्रमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिश्चेदसादरं मङ्गलाशासनवरे पुष्पंतोటి నీళ్లు రుద్దండి స్వామివారికి చూపించండి మొదలు ఓం మంగళాశాసనవరేర్మధాచార్యపురోగణై సర్వైశ్చపూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం మీరు కళ్ళ కట్టుకోండి అందరూ కూడా మానవజం జాతవే లోకానత్వం పురుషం జగదపి ప్రదక్షిణాయామై క్రియామా పరిపాలయామ్యాయేన వాచా పరసేంద్రియైవ ఏకదంతమును ఘోరపు బుద్ధయును వామహస్తము మెండుక గురుములు గజ్జరును మెల్లని చూపులు పుండుక
పుష్పరూపమున ఉన్నది కోరికలాదివ నీకు వృత్తిరన్ తొలుత అవిఘ్నమస్తముతు దూర్జనందన నీకు మొక్కెదన్ ఫలితము చేయమయ్యా నిన్ను ప్రార్థించుమది అటుకులు చితిదము దేవా సర్వకార్యేషు సర్వదా ఓం తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్ శ్రీమన్మహాగణాధిపతయే నమో నమః చెప్పండి మంత్రహీనం క్రియాహీనం భక్తిహీనం కామేశ్వరే యత్పూజితం నార సిద్ధార్పణమస్తు పాపోహం పాపకర్మాణం పాపాత్మానం రాహితం భవాం పాహి మాం కృపయా దేవా చరణాగతవత్సరాన్యథా చరణం నాస్కృతమేవ చరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్షో రక్ష రక్షో రక్ష రక్షో గణాధిపః బోలో విఘ్నేశ్వర మహారాజ్ కీ జై గణపతి బప్పా మోరియా గణపతి బప్పా మోరియా బోలో విఘ్నేశ్వర స్వామి ధర్మపుత్రియో సుప్రసన్నో వరదా భవతు విష్ణుర్గ్రీమాన్ భవ బ్రహ్మాజురాజుర్భవ ఆజురాజుర్భవ ఆయురాజుర్భవ త్రైదియం మధ్యదాం దీర్ఘమాయుః అశ్వదాయీ చగోదాయీ నరదాయీ మహాధనేధరం దేవసతాం దేవీం సర్వకామ్యార్థసిద్ధహే పుత్రపౌత్రధనంధాన్యవస్తస్వాధా వినోదం ప్రజానాం భవతి మాతః ఆయుష్మంతం కరోతు మాం చంద్రాభాం లక్ష్మీశానాం సూర్యాభాం శ్రీవాంచ దీర్ఘాయుష్మాన్ భవ మనోవాంఛ ప్రసిద్ధిరస్తు దీర్ఘసుమంగళీ భవ లక్ష్మీగణాక్షసిద్ధిరస్తు విఘ్నేశ్వర స్వామి అనుగ్రహగణాక్షసిద్ధిరస్తు సకల విద్యాదిప్రాప్తిరస్తు తథా భావక్షేత్రం పాదోదకం పావనం శుభం శ్రీదేవేశదయా పాత్రం దీపస్యాదినాన్నవం హితేంద్ర ప్రణవం వందే రమ్యజా మాతరం మునిం లక్ష్మీనారదమారంభం నారదామని మధ్యమాన్ యోనిత్యమత్యోదామోహ సిద్ధి ప్రథమేశ్వర జగత కరే సేవా మోద కపియ విఘ్నహరణ మూసకి సవారి గణనాయక నీ జనగణ కరతే జయకాలి జయ దేవ మంగళకర్తా స్వామి శ్రీ మంగళమూర్తి జన జన పూజయ హోతి కామనా పూర్తి గణ సుఖదాయక దేవ గణరాయ వాంఛిత ఫలపాయ చరణో మే ఆయా జయ దేవ ఏకదంత గజ ఆనన లంబోదర